कृतवरप्रदानादिवर्णनम् देवसर्वोमा च सर्वलोकजननी कमलाया देशकालवितता रमणीते साति मृदुवतसिका कुसुमा भोत्सङ्गघापि तव हृत्कमलस्था ब्रह्मशङ्करपदार्पणदक्षा सर्वलोकसुपदा द्रवचित्ता यत्कटाक्षलवमात्रपदस्थाः प्रार्थयन्त्यज शिवेन्द्रमुखा हि भारती प्रमुखसुन्दरयोषिद्गणमतीतबहुसुन्दररूपा आलिलिङ्गसि चतुष्करपद्मैः मन्दहासवदनां सरसार्थम् नित्यमुक्ता दोषदूरा त्वदूनादिकसद्गुणा त्वत्पादपूजने नित्यं बद्धकङ्कणभूषिता अभीष्टदाने भक्तानां कल्पवृक्षायिता रमा चिन्तामणिकामधेनु करुणासागरायिता लक्ष्मीपुरस्तापश्चाच्च दक्षिणोत्तरतश्च ऊर्ध्वाधरादिभागस्था जगत्सृजति पातिः गुणैस्तथा प्रसवितृवर्णीयगुणोर्जिता प्रकाशमतिमूर्तिश्च ध्येया बुद्धिप्रचोदिका दुरन्ना दुर्ग्रहत्वाच्च पातकादुपपातकात् स्वगायकत्राणदक्षा गायत्रीत्युदिता रमा सवितुर्द्योतकत्वाच्च भक्तेष्टप्रसवे रता चराचरप्रसविता सावित्री कमला स्मृता वागीसत्वात् वचोदानात् कीर्तिता च सरस्वती कान्तिरत्यादिदानात् सा भारतीत्यादिनामिका गुणपूर्णत्वयोगेन ब्रह्मवशे स्थिता ब्रह्माण्डान्तर्बहिर्व्याप्ता स्थूला सूक्ष्मा च मध्यमा कर्मणां गुणरूपाणां सर्वेषां च नियामिका यद्दयापाङ्गलेशेन त्वयिका सर्वसम्पदः स्वर्विरक्ति सद्भक्ति ज्ञप्तिर्मुक्तिर्व्रजन्तिः लोकातीता लोकपूज्या तवात्यन्तप्रिया मतां सर्वशक्ता सर्वसुखा सर्वलक्षणसंयुता अनेकगुणसम्पूर्णा पूर्णकामा च सर्वदा अप्रमेयापि समस्तपुरुषार्थदा महदैश्वर्यसौभाग्या तथापि त्वानुवर्तिनी स्मरति ध्यायति स्तौति नमत्यर्चति पश्यति तपति त्वां जपति च सेवते त्वां प्रतीक्षते नित्यावियोगिनी नम्रा सम्प्रार्थयति सर्वदा किमुतान्येल्पजीवाश्च मादृशा वृत्तिवर्जिताः दरिद्रा बन्धुरहिता अनाथा जीवनार्तिनः तेषां त्वत् प्रार्थनाकाङ्क्षा नाश्चर्यं भुवनत्रये श्रीवेङ्कटेशमधुस्वामिन ज्ञानानन्ददयानिधे शरणागतसन्त्राणभरणाभीष्टवर्षण श्रीशते रूपकर्माणि ब्रह्मरुद्राहिपादिभिः अगण्यानि ह्यवेद्यानि ह्यचिन्त्यात्यद्भुतानि च एवं पूर्णे त्वन्महिम्नि नाहं शक्तोऽस्मि वर्णने कश्चाहं का च मे शक्तिः किमिति स्तौमि मन्ददीः अलसोऽहमहङ्कारी चाज्ञो मूर्खषटक्कलः ज्ञानभक्त्यादिहीनश्च कामक्रोधादिपूरितः मनोजयादिहीनश्च सदा विषयलम्पटः पांसूनां वृष्टिबिन्दूनां मद्दोषाणां मितिर्नहि गुणास्त्वयि यथा पूर्णा दोषा पूर्णास्तथा मयि अलसत्वादहङ्कारात् अज्ञानाल्लोभतो मया दम्भात् प्रमादात् दाक्षिण्यात् स्वभावात् सङ्गतकृतान् अपरान् अपराधान् मे ह्यगणेयान् क्षमस्व माम्
स्मृतिं हरदूरान् मे विस्मृतिं ते विलोपय त्वत् स्मृतिं सम्प्रदेह्यद्य त्वत्समो नास्ति मे प्रियः त्वन्मनस्त्वद्गतप्राण त्वत्पादाम्बुजसंश्रितः तव भक्तोऽस्मि दासोऽस्मि शिष्यपुत्रोऽस्मि केवलम् भर्ता त्वमेव विश्वस्य स्मरामि त्वामहर्निशम् श्रीहरिर्मम हृत्पद्मकर्णिकास्तोति सुन्दरः पद्मासनसमासीद इन्द्रनीलसमद्युतिः कञ्जकोमलपादाब्जः कुङ्कुमादिकवर्णवान् वज्राङ्कुशध्वजाब्जाङ्कपादाब्जनखरक्तवान् कोणन्नूपुरसन्नादवलयाढ्यपदाम्बुजः अतसि पुष्पसङ्काश तेजःपुञ्जोरुरञ्जितः नितम्बे पीतवसन स्वर्णकाञ्चयञ्चितोच्युतः विरिञ्चाधारसौवर्णगम्भीराब्जाभनाभिकः ब्रह्माण्डगूहकमृदुश्लक्ष्णरेखात्रयोदरः धर्मस्तनो धर्मपृष्ठः श्लक्ष्णसूक्ष्मतनूरुहः श्रीवत्साङ्ककौस्तुभादिवैजयन्ती कृतम्बुजः उन्नतांसो जानुलम्बी बाह्वभीतिवरप्रदः कुङ्कुमाङ्के करतले शङ्खचक्रसुलक्षणः किङ्किणी कङ्कणलसद् वलयाङ्गदभूषितः कम्बुग्रीवसुबिम्बोष्टः कुन्दकुड्मलदन्तवान् आदर्शवत् दृश्यसूक्ष्मगण्डयुग्मसुमण्डितः सुनासो निमिषसुभ्रूः करुणापूर्णलोचनः शरत्पूर्णेन्दुवदनो नतनीलसुकुन्तलः अतुल्यतिलकोपेतो रत्नकुण्डलमण्डितः स्फुरद्रत्नकिरीटी च सर्वलक्षणसंयुतः जगद्विलक्षणश्रीमान् मधुबिम्बो नित्यचित्सुखः सूर्यकोटिप्रतीकाशः चन्द्रकोटिसुशीतलः अनन्तवेदैर्ब्रह्माद्यैरवेद्यो अप्राकृतो हरिः श्रीधराभ्यां समाश्लिष्टो ब्रह्मरुद्रेन्द्रसेवितः पूर्णानन्दज्ञानदयामूर्तिः परममङ्गलः मङ्गलाङ्को मङ्गलाङ्को भक्तमङ्गलदायकः करुणामृतपूर्णाभ्यां लोचनाभ्यां समीक्षते का चिन्ता मयिहामुत्र सर्वारिष्टं हरत्यसौ त्वत् पादाम्बुजविश्वासः सर्वाभीष्टं ददाति इति स्मरन्नहोरात्रं त्वामहं शरणं गतः भो स्वामिन् पूर्णकामस्त्वं सम्पूर्णैश्वर्यवानपि स्वप्रयोजनहीनोऽपि मायया बहुरूपवान् लोकोपकरणायैव त्वितरासाध्यकृत्यवान् भगवद्रीधारणं सेतोः अनायासेन कल्पनम् ब्रह्माण्डमद्भुतं स्थूलं क्षणेनोत्पादितं त्वया वहसि त्वमुपायेन बहुसूक्ष्ममृदूदरे एवं महाभारवहस्य विश्वकुटुम्बिनः करुणापूर्णसिन्धोः मम त्वदीयस्य सुसूक्ष्मलेशलवात्मकस्योद्धरणं कियत् ते श्रीवेङ्कटेशमधुस्वामिन् ज्ञानानन्ददयानिधे दुःखसागरमग्नं मां स्वीयं नोद्धरसे कुतः श्रीनिवासकृपापूर्ण भक्तपोषणदीक्षित संसारारण्यपतितं दयया नेक्षसे कुतः भक्तबन्धो दया सिन्धो त्वत्पादाब्जे नमाम्यहम् सूक्तासूक्तमिदं सर्वम् अपराधं क्षमस्व मे वरं वरद मे देहि भक्तिं त्वत्पादयो स्मृतिं सदा नामार्थविज्ञानं देहि हामुत्रसौख्यदम् श्रीस्वामितीर्थदुग्धाब्दौ श्वेतद्वीपे सुमण्डपे श्रीभूम्यां विहरन् विष्णो मुक्तिं भक्ताय देहि मे
प्रपन्नास सम्पदाप्तिः भूयात् ते मदनुग्रहात्। मम भक्तस्य ते गेहे स्वर्णवृष्टिर्दिने दिने अयुतायुश्च ते दत्तं पुत्रपौत्रास्त्वदायुषः शतपूरुषपर्यन्तं भुक्त्वा भोगाननेकशः ततो मत्पदमाप्नोषि इत्युक्त्वा तूष्णीं बभूवः। श्रीसूत उवाच भोः सौनकाद्यामुनयो निस्सङ्गाश्च तपस्विनः भक्तवश्यो वेङ्कटेशः प्रसन्नो भवति ध्रुवम्। यूयं गत्वा वेङ्कटेशं रमेशं नत्वा स्तुत्वा वेदवेद्यं सुभक्त्या भक्तेभ्योऽभीष्टार्थवर्षप्रबुद्धं सम्प्रीणीध्वं ते नमोऽभीष्टसिद्धिः। श्रीवेङ्कटेशस्य कथामृतं त्विदं माहात्म्यसारं सुतपस्विगम्यम्। श्रीवेङ्कटेशस्य महाप्रियप्रियं लोकोत्तरं देवर्षिप्रियं च समस्तपापौघविनाशकारणं समस्तपुण्यौघसमृद्धिकारणम्। श्रीवेङ्कटेशस्य पदारविन्दयोः सद्भक्तिवृद्धावसमानकारणम्। वक्तुः श्रोतुः पाठकस्य पारायणपरस्य च परात्परो वेङ्कटेशः प्रसन्नो भवति क्षणात्। स्तोत्रेणैव हि सन्तुष्टो वेङ्कटेशो रमा